हाँ, मम नाम ज्योतिः। अहं केन्द्रीयसंस्कृतविश्वविद्यालये वेदव्यासपरिसरे बलाहरे शिक्षाशास्त्री द्वितीयवर्षे पठन्ती अस्मि। मम अनुक्रमाङ्कः 12। अद्य अहं पर्यावरणीयजागरूकतायाः आवश्यकता इति विषयम् अधिकृत्य किञ्चित् वक्तुकामा अस्मि। अस्मिन् संसारे समस्तपदार्थानां समस्तप्राणिनां कारणभूता प्रकृतिः एव। प्रकृति मनुष्ययोः सम्बन्धः अत्यन्तः दृढः वर्तते। प्रकृत्याः अङ्कात् एव मनुष्यः समुद्भूतः। मनुष्यः स्व आवश्यकतानां पूर्तिं प्रकृत्याः एव करोति। तस्य मूलभूत आवश्यकताः वर्तन्ते भोजनम्, अन्नं, वस्त्रादिकं च। इत्थं शनैः मनुष्येन ज्ञानार्जनं कृतं। तदनु मनुष्येन स्वार्थस्य पूर्त्यर्थं प्रकृत्याः अत्यन्तं दोहनं कृत्वा प्रकृत्याः विनाशमेव कृतं। प्रकृत्याः विनाशेन मानवस्य गुणवत्तापूर्णजीवनस्य अपि ह्रासः जातः। अनेन कारणेन न केवलं पर्यावरणस्य प्रकृतेः हानिः अपि तु अस्माकं मानवसमुदायस्य कृते अपि महत् हानिः वर्तते। अनेन कारणेन विविधाः रोगाः दुष्परिणामाश्च समुत्पद्यन्ते। अधुना वयं ज्ञास्यामः यत् पर्यावरणं नाम किम्। पर्यावरणं पदमिदं द्वाभ्यां शब्दाभ्यां निष्पन्नं भवति। परिः धन आवरणम् इति। इत्यस्य अर्थः भवति मानवं परितः यत् सामाजिकं, राजनैतिकम्, आर्थिकं, प्राकृतिकम् आवरणम् अस्ति तदेव पर्यावरणम् इति। आङ्ग्लभाषायां पर्यावरणम् इत्यस्य शब्दस्य कृते एन्वायरन्मेण्ट् इति शब्दः प्रयुज्यते। एन्वायर्न् इत्यस्य अर्थः भवति इन् सर्कल् इत्युक्ते आवरणम् इति। मेण्ट् शब्दस्य अर्थः भवति आल् अरौण्ड् इत्युक्ते परितः। अर्थात् अस्माकं परितः या मानवं परितः यत् आवरणमस्ति तदेव पर्यावरणम् अस्ति इति। अधुना प्रश्नः उत्पद्यते यत् पर्यावरणस्य जागरूकतायाः आवश्यकता का अस्ति इति। तु सर्वप्रथमं तु आधुनिकः युगः औद्योगिकः वैज्ञानिकश्च वर्तते। अस्मिन् युगे अस्मिन् काले मनुष्येन स्वीयस्वार्थस्य पूर्त्यर्थं प्रकृतेः विनाशः कृतः अस्ति। प्राचीने वेदे ऋग्वेदे उक्तमस्ति मधुवातारितायते मधुक्षरन्ति सिन्धवः। इत्यस्य अर्थः भवति यत् प्रकृतिः स्वाभाविकेन सन्तुलनेन सर्वं मधुरं करोति इति। अधुना वयं संक्षेपेण पश्यामः यत् पर्यावरणीयजागरूकतायाः आवश्यकता का वर्तते। मानवेन वृक्षच्छेदेन, पर्यावरणप्रदूषणेन, पर्यावरणनाशेन च प्रकृतेः स्थितिः दूषिता कृता अस्ति। यदा अस्माकं परितः दूषितः वायुः, विषाक्तं जलं च भविष्यति तदा अस्माकं जीवनमपि गुणवत्तापूर्णं न भविष्यति। अतः एतदर्थं पर्यावरणीयजागरूकता आवश्यकी वर्तते। द्वितीयं मुख्यं कारणमस्ति स्वस्थस्य शरीरस्य कृते स्वस्थस्य पर्यावरणस्य महती आवश्यकता वर्तते। किमर्थं? यदि वयं विषाक्तं जलं पिबामः, यदि वयम् अशुद्धवातावरणे तिष्ठामः तदा अस्माकं स्वास्थ्यस्य उपरि अपि अधिकः प्रभावः भवति इति। तृतीयं कारणं वर्तते सामाजिकसन्तुलनाय पर्यावरणीयजागरूकतायाः आवश्यकता। अधुना प्रश्नः भवति यत् सामाजिकसन्तुलनं पर्यावरणेन कथमिति। तु अस्माकं यजुर्वेदस्य एकः मन्त्रस्य अंशः अस्ति यत् शान्तिः पृथिवी शान्तिरापः। इत्यस्य अर्थः भवति यत् प्रकृतेः शान्तिः सर्वस्य शान्तेः आधारः भवति। यदि प्रकृतौ शान्तिः इत्युक्ते सर्वत्र शान्तिः भवति इति। यदा अस्माकं पुरतः मानवस्य पुरस्तात् यदि विषाक्तं जलं या अन्नस्य अभावः, प्राकृतिकविपदः आयान्ति तदा मानवेषु वैरः, कलहः, द्वेषः इत्यादि मानसिकाः रोगाः समुत्पद्यन्ते। एतदर्थं पर्यावरणीयजागरूकतायाः महती आवश्यकता वर्तते। चतुर्थं कारणमस्ति भाविपीढी जनानां कृते शुद्धवातावरणस्य आवश्यकतार्थं पर्यावरणीयजागरूकता। वयं तु
शुद्धे वातावरणे जन्म प्राप्तवन्तः, किन्तु ये आगामी मनुष्याः मानवाः अस्माकम् आगामी पीढी वर्तते तस्याः कृते तु किमपि शुद्धं न अवशिष्यते। तदर्थं तेषाम् उत्तमगुणवत्तापूर्णजीवनस्य यापनार्थं उत्तम वातावरणस्य पर्यावरणस्य महती आवश्यकता वर्तते। इतः परं वयम् अग्रे चिन्तयितुं शक्नुमः यत् पर्यावरणजागरूकतया एव पर्यावरणस्य समस्यानां ज्ञानं भवति, पुनश्च वायुप्रदूषणस्य या भूमिप्रदूषणस्य, ध्वनिप्रदूषणस्य, पुनश्च प्रकाशप्रदूषणस्य विभिन्नानां कारणानां ज्ञानं पर्यावरणजागरूकतया एव भवति। यदि मानवः गुणवत्तापूर्णं जीवनं यापयितुम् इच्छति तदा पर्यावरणं तु निश्चयेन रक्षणीयम् इति। यदा वयं दूषिते वातावरणे तिष्ठामः तदा अस्माकं शरीरस्य उपरि अपि प्रभावः, अस्माकं समाजस्य उपरि प्रभावः, पुनश्च अस्माकं समस्तस्य जगतः उपरि अपि प्रभावः भवति। अतः अस्माभिः सर्वैरपि पर्यावरणस्य संरक्षणार्थं प्रयत्नाः कर्तव्याः, पुनश्च स्वसंस्कृतेः रक्षणार्थं प्रयत्नाः विधेयाः इत्युक्त्वा अहम् अत्रैव विरमामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादाः।